नारायणाखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्द नाम गोविन्दा गोविन्द गोविन्द पुरा हयग्रीवमहासुरेण षष्टान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुख ब्रह्म मुखाधृतेषु सत्यव्रतस्य द्रमिताधिभर्तुः नदी जले दर्पयतस्तदानी कराञ्जलो जलो सञ्ज्वलिता कृतिस्त्वम् अदृश्यता कश्चन बालमीनः क्षिप्तम् जले त्वाम् चकितम् विलोक्य निन्ये भूपात्रेण मुनिः स्वल्पैरहो स्वल्पैरहोभिः कलशीम् च कूपम् पापीं सरश्चानशिषे विभूत्वम् योगप्रभावाद्भवदाग्नयैव नीतस्तदस्त्वम् मुनिना पयोधिम् पृष्टो गुना कल्पदि दृक्षु मेहम् वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधार धार परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवाहीण्युद्घूर्न मानः शरणम् व्ययौत्वा धराम् त्वदादेशकरीमवाप्ताम् नौरूपिणीमारुरुः स्तुदाते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुदेराविरभूर्महीयान् झषा कृतिम् योजन लक्ष्यदीर्घा दधानमुच्चैस्तरते जसम् त्वाम् निरीक्षतुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिम् बबन्धुः मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानोऽवरेण तेन ज्ञानम् परम् चोपदिशन्नचारीः कल्पावधौ सप्त मुनिन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तम् वैवस्वताख्यम् अनुवादधानः क्रोधादयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तम् निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे दधानः प्रभञ्जनागारपते प्रपायाः नारायणाखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्द गोविन्दा गोविन्दा